सागर नौर संगा श्रीकेट भारी हृदये गगदाधिवासा गौरी त्वमेव शशि मौलिकृतं प्रतिष्ठा ईषत्स्वाहासममलं परिपूर्णचन्द्र बिम्बानुकारी कनकोत्तमकान्तिकान्ताम् अद्यद्भुतं बृहतमाशरुषा तथापि वक्त्रं विलोक्य सदा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रकुटे कराल मुदगच्छ शङ्खसदृशत्सवियन्न सत्य प्राणान् मुमोच्य महिषब्ददेव चित्रम् केचिद्यते हि कुपितं दगदर्शनेन देवे प्रसिद्ध परमा भवति भवाय सत्य विनाशयसि गोपवतीं कुलानि विघ्नाथमेतदधुनेव यदस्तमेतत् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशासि न दशीदति धर्मवर्ग धन्यासेव निवृतात्मजभूत्युदारा तेषां सदाभ्युदयदा भवति प्रसन्ना धर्माणि देवि सकलानि सदैव कर्म नृत्यादत प्रतिदिनाद लोकत्रयेऽपि फलदाननु देवि तेन दुर्गे स्मृतां हरसिभिषिमसर्गजान्त स्वस्ते स्मृतां हतिमतेव शुभं ददासि दाय सदार्गचित्ता विरहते जगदुपैति सुखं दधेति कुर्वन्तु नाम नरकाय चिराय पापाम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्त मतवेति नन्नमहितापि निहंसि देवि द्रष्टैव किन्न भवति प्रकरोति भास्म सर्वासुरान् नरषुयत्प्रहिणोषि शास्त्रान् लोकान् प्रयान्तु रिपवोऽपिषाद्रपूता ईत्थं मतिर्भवति तेष्वहितेषु धातवे खड्गप्रभानि गरवेश्वरणे तदोग्रे स्थूलाग्रक्रान्तिनिवहेन दशोऽसुराणाम् यन्नागताशुभिलयमं शुभदिन्दुखण्ड योग्याननं तव विलोकयतं तदेतत् दूरवृत्तशमनं तव देविशीलं भूपं तथेतदविचिन्त्यमतुल्यमन्ये वीर्यं होतु देवपराक्रमाणां वैरिष्वपि प्रकटिते वदया त्वयेथाम् तेनोपमा भवतु तस्य पराक्रमास्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्ट्वा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्राता त्वया समरमूर्धनि देवि हत्वा नीतादिवारिपुगणा भयमप्यपास्त मधमाकमुन्मदसुरान् विभवां नमस्ते शूलिने पाहि नो देवी पाहि खड्गेन दाम्बिके घण्टाध्वनेन वाहि चापद्यानि ध्वनेन च प्राच्या रक्षा प्रतिष्ठायं चण्डिके रक्ष दक्षिणे ब्राह्मणेन तमशूलस्य उत्तरस्य तदैश्वरे भूम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि ते रघुमान् तथा भुमन् खड्गशूलगदादीनि यानि रात्राणि दाम्बिके करवल्लभसङ्गीनि ते रक्षमान् रक्ष सर्वदा ऋषिरोवाच एवं सदासुरादिभ्ये कुसुमेतनन्दनोद्भवेद् अर्चितां जगदा धात्रे तथा गन्धानुलेपने भक्त्या समस्रेदिश्रीतिशे धुव्ये धूपेषु धूपिता प्रसाद सोमुखे समस्तान् प्रणतान् सुरान् देव्युवाचः वीर्यतां प्रतिष्ठां सर्वे यदस्मूर्तो विवाञ्छितान् देवाउतो भगवत्या कृतं सर्वो न किञ्चिद्वशिष्यते यदियं नहितं शत्रुरस्माकं महिष्यासुर यदि चापि वरो देव्यास्माकं महेश्वरे संस्कृता तन्नो इन्धेदा परमापदम् यस्य मृत्यस्रे विश्वं त्रोत्यमलान्ने तस्य विधिधनराजसम्प्रदां वदेयातं प्रसन्नातं भवेदारु सर्वदाम्बिके ऋषिरोवाच इति प्रसादिता दिव्ये जगतो ते तथात्मना तथेति कुतवा भद्रकाले बभूवन्तहितान्द्रुपैत्येतं कथितं भूपं सम्भूतासा यथा पुरान् देवी देवशरीरेभ्य जगत्त्रय हितेष्णि पुनश्च गौरीदेहात् सा समुद्भूता यथा भुवान् वधाय दुष्ट दैत्यानां तथा शुम्भ निशुम्भयो रक्षणाय च लोकानां देवानामुपकारिणे
તત્સુણસ્ય મયા ખ્યાતામ યથાવત કથયામિ તે સંતો યજમાનસ્ય કામાઃ. શ્રીફળની ચોટલી બધી જગ્યાએ ફેરવી લીધી. દરેક યજમાન ભાઈઓને નમ્ર વિનંતી, પોતાનો જમણો પગ આગળ લઈ લ્યો. એક જમણો પગ જ આગળ લેવાનો છે. આ યજમાનો જે 10 બેઠા ને એની સિવાય કોઈ શ્રીફળ હોમવાનું નથી હો ભાઈ. આ 10 યજમાનો જ પેલા હોમવાનું છે. રેડી? સ્વાહા કોણ ત્યારે હોમ જો ભાઈ. નમો દિવ્યે મહાદેવ્યે શિવાય સતતં નમઃ નમઃ પ્રકૃતિ ભદ્રાય નિયતા પ્રણદા સુરદામ સ્વાહા. બોલીએ કુળદેવી માતજી. ચાલો ભાઈ ન્યાય એક ફૂગી ફળ આપી દો અને ધારાવાડી શ્રીફળ ઉપર આપો. બાકી સર્વભૂતેષુ શક્તિરૂપેણ સંસ્થિતા નમસ્તસ્યે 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 નમો નમઃ યા દેવી સર્વભૂતેષુ લજ્જારૂપેણ સંસ્થિતા નમસ્તસ્યે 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 નમો નમઃ સ્વાહા. એ સૂચિ લઈ અને